These are the shlokas from the lesson Bhartrhari Subhashitani. Let us try to learn them. The first one is Ajñah Sukhamadhyah अज्ञः सुखमाराध्यः Sukhataramadhyate Visheshajñah सुखतरमाराध्यते विशेषज्ञः Jnanalavadurvidagdham ज्ञानलवदुर्विदग्धम् Brahmapi Naram Naranjayati. ब्रह्मापि नरं न रञ्जयति. Second shloka is आरम्भगुर्वीक्षयिणी क्रमेण आरम्भगुर्वीक्षयिनी क्रमेण लघ्वीपुरा वृद्धिमुपैति पश्चात् लघ्वी पुरा वृद्धिमुपैति पश्चात् दिनस्य पूर्वार्ध परार्ध भिन्ना दिनस्य पूर्वार्धपरार्धभिन्ना सा एव मैत्री खलसज्जनानाम्. छायेव मैत्री खलसज्जनानाम्. The third shloka is परिवर्तिनि संसारे परिवर्तिनि संसारे मृतः को वा न जायते मृतः को वा न जायते स जातो येन जातेन स जातो येन जातेन याति वंशः समुन्नतिम्. याति वंशः समुन्नतिम्. Fourth shloka is कुसुमस्तबकस्येव कुसुमस्तबकस्येव द्वयी वृत्तिर्मनस्विनः द्वयी वृत्तिर्मनस्विनः मूर्ध्नि वा सर्वलोकस्य मूर्ध्नि वा सर्वलोकस्य शीर्यते वन एव वा. शीर्यते वन एव वा. Fifth shloka is सिंहः शिशुरपि निपतति सिंहः शिशुरपि निपतति मदमलिन कपोलभित्तिषु गजेषु मदमलिनकपोलभित्तिषु गजेषु प्रकृतिरियं सत्त्ववताम् प्रकृतिरियं सत्त्ववताम् न खलु वयस्तेजसो हेतुः. न खलु वयस्तेजसो हेतुः. Sixth shloka is दानं भोगो नाशस्तिस्रो दानं भोगो नाशस्तिस्रो गतयो भवन्ति वित्तस्य गतयो भवन्ति वित्तस्य यो न ददाति न भुङ्क्ते यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवति. तस्य तृतीया गतिर्भवति. Seventh shloka is दुर्जनः परिहर्तव्यो दुर्जनः परिहर्तव्यो विद्ययालङ्कृतोऽपि सन् विद्ययालङ्कृतोऽपि सन् मणिनालङ्कृतः सर्पः मणिनालङ्कृतः सर्पः किमसौ न भयङ्करः. किमसौ न भयङ्करः. Eighth shloka is सम्पत्सु महतां चित्तम् सम्पत्सु महतां चित्तम् भवत्युत्पलकोमलम् भवत्युत्पलकोमलम् आपत्सु च आपत्सु च महाशैलशिला सङ्घातकर्कशम्. महाशैलशिला सङ्घातकर्कशम्. Ninth shloka is श्रोत्रं श्रुतेनैव न कुण्डलेन श्रोत्रं श्रुतेनैव न कुण्डलेन दानेन पाणिर्न तु कङ्कणेन दानेन पानिर्न तु कङ्कणेन विभाति कायः करुणापराणाम्
विभातिकायः करुणापराणां परोपकारैर्न तु चन्दनेन. परोपकारैर्न तु चन्दनेन. 10th shloka is छिन्नोऽपि रोहति तरुः छिन्नोऽपि रोहति तरुः क्षीणोऽप्युपचीयते पुनश्चन्द्रः. क्षीणोऽप्युपचीयते पुनश्चन्द्रः. इति विमृशन्तः सन्तः इति विमृशन्तः सन्तः सन्तप्यन्ते न विप्लुतालोके. सन्तप्यन्तेन विप्लुतालोके. These are the shlokas from Bhartruhari Subhashitani. So you can learn for the examination. This is Dr. Srinivas Ravindaram, cell number 95501 222 88. Thank you. God bless you.